आगच्छन्तु प्रियछात्राः, अद्य वयं दीपकं प्रथमः भागः इति षष्ठीकक्षायाः संस्कृतपाठ्यपुस्तकस्य 15 पाठः वृक्षाः सत्पुरुषाः इव इति पाठस्य श्लोकानाम् उच्चारणाभ्यासं कुर्मः। छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव। दशकूपसमावापि दशवापि समो ह्रदः दशह्रदसमः पुत्रः दशपुत्रसमो द्रुमः। अहो येषां वरं जन्म सर्वप्राण्युपजीवनं सुजनस्येव येषां वै विमुखा यान्ति नार्थिनः। परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकाराय इदं शरीरम्। पुष्पपत्रफलच्छाया मूलवल्कलदारुभिः धन्या महीरुहा येषां विमुखा यान्ति नार्थिनः। पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाहाः परोपकाराय सतां विभूतयः।